बिल्वाष्टकम्। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्मपापसंहारम् एकबिल्वं शिवार्पणम्। त्रिशाकैर्बिल्वपत्रैश्च अच्छिद्रै कोमलैः शुभैः शिवपूजां करिष्यामि एकबिल्वं शिवार्पणम्। दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम्। सालग्रामेषु विप्रेषु तटाके वनकूपयोः यज्ञकोटिसहस्राणाम् एकबिल्वं शिवार्पणम्। दन्तिकोटिसहस्रेषु अश्वमेधशतानि च कोटिकन्या प्रदानेन एकबिल्वं शिवार्पणम्। एकं च बिल्वपत्रं च कोटियज्ञफलं लभेत् महादेवस्य पूजार्थम् एकबिल्वं शिवार्पणम्। काशीक्षेत्रनिवासं च कालभैरवदर्शनम् गयाप्रयागमे दृष्ट्या एकबिल्वं शिवार्पणम्। उमया सह देवेशं वाहनं नन्दिशङ्करम् मुच्यते सर्वपापेभ्यो एकबिल्वं शिवार्पणम् एकबिल्वं शिवार्पणम्।